आजो अनन्ताय नित्याय शुद्धाय आजो अनन्ताय नित्याय शुद्धाय सच्चिदानन्द नन्द गुरु सच्चिदानन्द नन्द गुरु आजो अनन्ताय नित्याय शुद्धाय आजो अनन्ताय नित्याय शुद्धाय सच्चिदानन्द नन्द गुरु सच्चिदानन्द नन्द गुरु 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 सच्चिदानन्द नन्द गुरु सच्चिदानन्द नन्द गुरु शशि शेखराय नमो नारायणाय हरि हरि शशि शेखराय परब्रह्मानन्द गुरु परब्रह्मानन्द गुरु सच्चिदानन्द नन्द गुरु सच्चिदानन्द सच्चिदानन्द नन्द गुरु सच्चिदानन्द नन्द गुरु नमो नारायणाय हरि हरि शशि शेखराय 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 परब्रह्मानन्द गुरु परब्रह्मानन्द गुरु सच्चिदानन्द नन्द गुरु सच्चिदानन्द नन्द गुरु सच्चिदानन्द नन्द गुरु सच्चिदानन्द नन्द गुरु गुरु मे गुरु मे गुरु मे गुरु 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 सच्चिदानन्द नन्द गुरु करुणा कृपामय मेरे गुरु तुम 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 ब्रह्मा शिवा हरि नारायण तुम गुरु गुरु नमो नमः गुरु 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 नमो
पश्यन्ति सर्वे दक्षं विभागं परमेश्वरभूतं यत्पुण्डरीकं पुनमद्धसङ्गस्थम् तत्राविदग्रं गगनं विशाखस्तस्मिन् निरन्तस्तदुवासितव्यम् यो वेदादो स्वरः प्रोक्तो वेदान्तेन प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः सुवर्चनः पवित्रेण वितर्षणिः यः पोधा स पुनातु माम् पुनन्तु मादेव जनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीप्यत अग्ने कृत्वा क्रतुर्वृणो यते पवित्रवर्तिः अग्ने विदधमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां देव सवितः पवित्रेण समेन च इदं ब्रह्म पुनीमहे ईश्वरेति पुनति देव्यागात् यस्यैवत्वै स्थलवो वीतष्ठाः तया वदन्तः सधमाद्येषु वयज्ञस्यामपदयोरीणाम् वैश्वानरो रश्मिभिर्मा पुनातु वातः प्राणेन शिरोमयो भूः व्यावापृथिवी पयसा पयोभिः ऋतामरी यज्ञे मामुनीनाम् बृहद्भिः सवितस्त्रुभिः वरिष्ठैर्देवमन्मभिः अग्ने दक्षैः पुनाहि माम् येन देवा अपुनत येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरद्धेति ऋषिभिः संहृतकुम्भसम् सर्वगुंसभूतमश्चापि स्वतितं मातरिश्वरा पावमानीर्यो अध्येति ऋषिभिः संहृतकुम्भसम् तस्मै सरस्वती दुहे क्षीरकुम्भर्तिर्मधोदकम् पावमानी स्वस्तयनीः सुदुहाहि पुरस्वतीः ऋषिभिः संहृतो रथः ब्राह्मणे समृतकुम्भितम् पावमानी छन्दुनः इमल्लोकमथो अमुम् कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्त्रयनीः सुदुघाहि कृतश्रुतः ऋषिभिः संहृतो रसः ब्राह्मणे समृतकुम्भितम् येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु माम् प्राजापत्यं पवित्रम् शतोद्यामगुं हिरण्मयम् तेन ब्रह्मविदो वयम् पूतं ब्रह्म मुनीमहे इन्द्रस्वनीति सह मा पुनातु सोमस्वस्त्या वरुणः समीत्या यमो राजा ब्रह्मणाभिः पुनातु माम् मोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छय्यो रावणीमहे गातु यज्ञाय गातु यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्ति गातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनोभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः
स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं भर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वस्मि सत्यं वस्मि अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्धात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठते सर्वं जगदिदं त्रैलजवेशे सर्वं जगदिदं त्रयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पराणि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वायोगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमा त्वं ब्रह्मभूर्भुवस्वरो गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितम् तारेण रुद्धम् एतत्त्वममलस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् सगुंहिता सन्धिः सैषा गणेशविद्या गणकऋषिः नृचिद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् रतं च वरदं हस्तेर्बिभ्राणं मूषकध्वजम् रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुनिभ्राङ्गं रक्तपुष्पैः सुपूजितम् भक्तानुकम्पिलं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शपथाय श्रीवरदमूर्तये नमो नमः प्रजनने ब्रह्मातिष्ठतो पादयोर्विष्णुस्तिष्ठतो हस्तयोर्हरस्तिष्ठतो वाक्पोरिन्द्रस्तिष्ठतो जठरे अग्निस्तिष्ठतो हृदये शिवस्तिष्ठतो कण्ठे वसवस्तिष्ठन्तो वक्त्रे सरस्वती तिष्ठतो नासयोर्वायुस्तिष्ठतो नयनयोश्चन्द्रादित्यो तिष्ठेताम् कर्णयोरश्विनो तिष्ठेताम् ललाटे रुद्रास्तिष्ठन्तो मूर्धादित्यास्तिष्ठन्तो शिरसि महादेवस्तिष्ठतो शिखायां वामदेवस्तिष्ठतो पृष्ठे पिनाकी तिष्ठतो पुरतः शूले तिष्ठतो पार्श्वयो शिवाशङ्करो तिष्ठेताम् सर्वतो वायुस्तिष्ठतो
ततो बहिः सर्वतो अग्निज्वालामालाविवृतस्तिष्ठतु सर्वे शृङ्गे सर्वा देवता यथा स्थानं तिष्ठन्तु मागुं रक्षन्तु अस्मान् सर्वान् रक्षन्तु ॐ अग्निर्मे वातिश्रितः वाग्हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि वायुर्मे प्राणे श्रितः प्राणो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि सूर्यो मे चक्षुषि श्रितः चक्षुर्हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि श्रितः मनो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे श्रिताः श्रोत्रं हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि आपो मे रेतसि श्रिताः रेतो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पृथिवी मे शरीरे श्रिता शरीरं हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि ओषधिवनस्पतयो मे लोमसि श्रिताः लोमानि हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि इन्द्रो मे बले श्रितः बलगुं हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पर्जन्यो मे मूर्धि श्रितः मूर्धा हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि ईशानो मे मन्यो श्रितः मन्युर्हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि आत्मा आत्मनि श्रितः आत्मा हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पुनर्म आत्मा पुनराविरागात् पुनः प्राणः पुनराकूतमागात् वैश्वानरो रश्मिर्नावृधानः अन्तस्तिष्ठत्वमृतस्य गोपाः आराधितो मनुष्यैस्त्वं सिद्ध्यैर्देवासुरादिभिः आराधयामि भक्त्या त्वामाङ्ग्रहाण महेश्वर आत्मा महन्तु हरयस्य चेतश्वेतेरश्वैः सह हेतुमद्भिः वादादवैर्बलबुद्धिर्मनोदवैरायाय शीघ्रं मम हव्याय सर्वो ईशानमावाहयामि स्वामिन् सर्वजगन्नाथ यावत्पूजावसानकम् तावत् त्वं प्रीतिभावेन लिङ्गेऽस्मिन् सन्निधिं कुरु अस्य श्रीरुद्रस्य प्रश्नस्य अनुष्टुप्छन्दः अघोरषिः अमृतानुष्टुप्छन्दः श्रीशङ्करमूर्तिस्वरूपो योऽसादित्यः स एष परमपुरुषस्य मृत्युञ्जयत्र्यम्बकरुद्रो देवता अग्निकृतजलरायानिष्टकाय सकलस्य रुद्राध्यायस्य श्रीरुद्रो देवता एका गायत्री छन्दः तिस्रोऽनुष्टुभः तिस्रः पङ्क्तयः सप्तानुष्टुभोऽन्ये जगत्यो परमेष्ठी ऋषिः जगते छन्दः अस्माकं सर्वेषां समस्तपापक्षयार्थे न्यासे विनियोगः ॐ अग्निहोत्रात्मने अङ्गुष्ठाभ्यां नमः ॐ दर्शपूर्णमासात्मने दक्षिणेभ्यां नमः ॐ चातुर्मास्यात्मने मध्यमाभ्यां नमः ॐ निरूढपशुबन्धात्मने अनामिकाभ्यां नमः ॐ ज्योतिष्ठोमात्मने कशिशिराभ्यां नमः ॐ सर्गकर्तात्मने करतलकरष्टाभ्यां नमः ॐ अग्निहोत्रात्मने हृदयाय नमः ॐ दर्शपूर्णमासात्मने शिरसे स्वाहा
ध्यायेदीप्तसिद्धये ध्रुवबलं विप्रोऽभिषिञ्चेत् शिवम् ब्रह्माण्डौ व्याप्तदेहा भद्रहिमरुदा भासमाना भुजङ्गैः कण्ठे कालाः कपर्दाः दण्डहस्ताः त्रक्षारुद्राक्षभूषा प्रतपयहरा शाम्भवा मूर्तिभेदा रुद्राश्री रुद्रसूक्तः प्रणतिर्भवानः प्रयच्छन्तसौख्यम् कैलासशिखरे रम्ये शङ्करस्य शिवालये देवतास्तत्र मोदन्ते तन्मे मनशिवसङ्कल्पमस्तु शुद्धस्फटिकशङ्काशं शुद्धविद्याप्रदायकम् शुद्धपूर्णं चिदानन्दं सदाशिवमहं भजे शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सोश्च मे प्रसोश्च मे शीलञ्च मे लयश्च मरुतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयच्च मे धीमाजुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे इळादेवहोर्मनुर्यज्ञनेर्बृहस्पतिरुक्था मदानि सगुंसि सद्विश्वे देवा सोक्तवातः पृथिव्यातर्वामाहि गुंसेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुमदिष्यामि मधुमयेन् देवेभ्यो वाचमुद्यासगुंसश्रोषेण्याम् मनुष्येभ्यस्तम् मा देवा अवन्तु शोभायै पितरो नुमन्तु ॐ शान्ति शान्ति शान्तिः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमण्यवतो कैशवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदरे नमः निरातैष शिवतमा शिवं बभूवते धनुः शिवाशरव्यायातभदया नो रुद्रमृळया या ते रुद्रशिवा तनूरघोरा पापनाशिनी तया नस्तनुभाषन्तमया गिरिशन्ताभिचाकशीः या विशृङ्गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रतान् कुरु माहि पुंसेः पुरुषं जगत् शिवे नमतसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमदासद अध्यमोदधिभक्ता प्रथमो देव्योऽभिषग अहेकश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असो यः साम्रो अरुण उत बभ्रस्तु मङ्गलः ये चेमागुं रुद्रा अभितो दिक्षुश्रुता सहस्रशो वैशागुंहेण ईमहे असौ व्योमसर्पति नीलग्रीवो विलोहितः उदैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वाभूतानिष्टो विलयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य तत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुभयोराज्ञयोज्याम् याश्च ते हस्तैषवः पराता भगवो अवदत्यधनस्तगुं सहस्राक्षजलेषु ते निशीर्य शल्यानां मुखा शिवो नः सुमना भव विज्जन्धनः कपर्दिनो विशल्यो बाणवागुम्पुता अनेशन्नस्येषव आभुरस्य निषङ्गतिः या ते हेतुर्मीढुष्टमहस्ते बभूव ते धनुः तयास्मान्
विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अश्वायुधायानादराय विष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वरः अथो य इषुधिस्तवारे अस्मन्निधे हितम् श्रीशम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय द्विषीमते पथीनां पतये नमो नमो बभ्रुजाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो सहेत्यै जगतां पतये नमो नमो रुद्राय तथाविने क्षेत्राणां पतये नमो नमः सूताय हन्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वानिवस्कृतायौषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्नीनां पतये नमो नमः कृष्णवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निर्व्याधिनां पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः श्रीकाव्यभ्यो जिघागुंसद्भ्यो मुष्णतां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चरद्भ्यः प्रगन्तानां पतये नमो नमः पुष्णीशिरे गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्रेभ्योऽष्टपतिभ्यश्च वो नमः व्याधिनेभ्यो विविद्धन्येभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुम्भलेभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः शिशुभ्यो धन्वकृभ्यश्च वो नमो नमो मृगयुभ्यश्वनेभ्यश्च वो नमो नमः स्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च
पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मीढुष्टमाय चेषुमते च नमो हस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नम आशवे च धिराय च नमः शीघ्र्याय च शीघ्राय च नम ऊर्ध्याय च वस्वन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जघन्याय च बुद्धियाय च नमः सोऽभ्याय च प्रतिसर्गाय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम आशुषेणाय चाशुरथाय च नमः शूराय च वभिन्दते च नमो वर्मिणे च वरूथिने च नमो बिल्विने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च सुधिमते च नमस्तीक्ष्णेशवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च वत्याय च नमः काट्याय च नीप्याय च नमः सूत्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नम ईध्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः साम्राय च रुणाय च नमः शङ्गाय च पशुपतये च नम उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्ये च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कोल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय च लाद्याय च नमः षष्ट्याय च फेन्याय च नमः सिगत्याय च प्रवाह्याय च नमनिर्ण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ट्याय च नमः पागुंसव्याय च रदस्याय च नमः शुष्याय च हरित्याय च नमो लोप्याय चोलप्याय च नम ऊर्ध्याय च शून्याय च नमः पर्ण्याय च पर्णशत्याय च नमो पगुरमाणाय चाभिघ्नते च नम आक्षिदते च प्रक्षिदते च नमो वह्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मा
या ते रुद्र शिवा तनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागुं रुद्राय तपसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिम् यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो मयस्कृधि क्षयद्वीराय नमसा विधेमते यच्छञ्चयोश्च मनुरायते पिता तदस्यामतवरुद्रप्रणीतौ मानो महान्तमुतमानो अर्धकं मानौक्षन्तमुतमानौक्षिणम् मानो वधेः पितरं मोदमातरं प्रियामानस्तनुवो रुद्ररीर्षः मानस्तोकेतनये मान आयुष्मानो गोषुमानो अश्वेशरीर्षः वीरान्मानो रुद्रभामितो वधीर्हविष्वन्तो नमसा विधेमते आरात्ते गोध्न उत पूरुषघ्ने क्षयद्वीराय सुम्नमस्येते अस्तु रक्षाजनो अधिजनेव ब्रूह्यः जनः शर्म यच्छद्विपरहाः स्तुहि श्रुतं कर्त सदैयवानं मृगन्न भीममुपहत्तुमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवमन्तु सेनाः परिणो रुद्रस्य हेतुर्वृणत्वपरित्वेषस्य दुर्मतिरघायोः अवस्थिरामगवद्भ्यस्तनुश्रमेभ्यस्तोकायतनयाय मृळया मीढुस्तम शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्रिं वसान आचर पिनाकं बिभ्रदागहि विकीर्तविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुम्भेदयोन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृधि सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम् तेषागुं सहस्रयोजने वधन्वानि तन्वसि अस्मिन्महत्यर्णवेन्दरिक्षे भवा अधि नीलग्रीवाश्चितिकण्ठाः सर्वा अधः क्षमाचराः नीलग्रीवाश्चितिकण्ठादिवगुं रुद्रा उपश्रिताः ये वृक्षेषु तस्मिन्दरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथां पथिरक्षयैलभृदायुव्यधः ये तीर्थानि प्रचरन्ति श्रिकावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रामितस्थिरे तेषागुं सहस्रयोजने वधन्वानि तन्वसि नमो रुद्रेभ्यो ये पृथिव्यां ये तरिक्षे ये दिव्येषामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृळयन्तु ते युष्मो यश्च नोद्रे स्थितं भोजं भेदधामि त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सु यो
तमस्तु हेयस्सुषस्वधन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्मामहेशो मनसाय रुद्रन्नमोभिर्देवमसुरन्दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमर्शनः ये ते सहस्रमयुतं पाशा मृत्यो मृत्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्येनाप्यायस्व सदा शिवो अग्ना विष्णो सदोषसे मा वर्धन्तु वाङ्गिरः जिम्नेर्वाजेभिरागतम् वादश्च मे प्रसवश्च मे प्रयतिश्च मे प्रचितिश्च मे भीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तं च महाधीरं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च महोदश्च मे सहश्च आयुश्च मे जरा च आत्मा च मे तनोश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परोगुंसि च मे शरीराणि च मे ज्येष्ठं च महाधिपत्यं च मे मन्युश्च मे भावश्च मे मश्च मे म्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रथिमा च मे वर्ष्मा च मे द्राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे तिशिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपथं च मरुद्धं च मरुद्भिश्च मे कृप्तं च मे कृप्तिश्च मे मतिश्च मे सुमतिश्च मे शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सोश्च मे प्रसोश्च मे शीलञ्च मे लयश्च मरुतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे शोषा च मे सुदिनञ्च मे ऊर्च मे सोनृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधुच मे सद्भिश्च मे सपेतिश्च मे कृशिश्च मे वृष्टिश्च मे चैत्रञ्च मौद्भिद्यञ्च मे रयिश्च मे राजश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे बहुच मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे क्षतिश्च मे भूयवाश्च मे च मे क्षुच्च मे व्रीहयश्च मे यवाश्च मे माषाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे
च मे गिरयश्च मे पर्वताश्च मे शिखराश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे श्रीसञ्च मे त्रपुश्च मे श्यामञ्च मे लोहञ्च मे अग्निश्च महापश्च मे विरुधश्च म ओषधयश्च मे कृष्णपत्स्यञ्च मे कृष्णपत्स्यञ्च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्तां वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसुच मे वसतिश्च मे कर्म च मे शक्तिश्च मेऽर्थश्च म एमश्च म इतिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे श्विनौ च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगुंशुश्च मे रश्मिश्च मे दाभ्यश्च मे धिपतिश्च म उपागुंशुश्च मे दर्यावश्च म इन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्धी च म आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे नरश्च म ऋतुग्रहाश्च मे ऋग्राह्याश्च म इन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्तृतीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्टश्च मे अग्निवतश्च मे हार्योजनश्च मे इन्द्रश्च मे बर्हिश्च मे वेदिश्च मे धिष्णियाश्च मे श्रुतश्च मे तमसाश्च मे ग्रावाणश्च मे स्वरवश्च म उपरवाश्च मे धिषवणे च मे द्रोणकलशश्च मे वायव्यानि च मे भूतभृच्च म आधवनीयश्च म आग्नेर्धं च मे हविद्धानं च मे ग्रहाश्च मे सदश्च मे पुरोणाशाश्च मे पशदाश्च मे बभृतश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे शक्वरीरङ्गुलज्योतिषश्च मे यज्ञेन कल्पन्तामृच्च मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मरुतश्च मे व्रतञ्च मे होरात्रयोर्विष्ट्या बृहद्रतन्तरे च मे यज्ञेन कल्पेत गर्भाश्च मे वत्साश्च मे मे त्रवी च मे नित्यवाक् च मे नित्यौहि पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाक् च मे तुर्यौहि च मे पष्ठवाक् च मे पष्ठौहि च म उक्षा च मे वशा च मर्षभश्च मे देहश्च मे नग्वान् च मे धेनुश्च मायुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् श्रोत्रै यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च
षट्त्रिगुंशच्च मे चत्वारिगुंशच्च मे चतुश्चत्वारिगुंशच्च मे अष्टाचत्वारिगुंशच्च मे आगश्च प्रसवश्च पिलश्च क्रतुश्च सुवश्च मूर्धारव्यष्टियश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च इडारे बहोर्मनुर्यज्ञनेर्बृहस्पतिरुक्था मदानि सगुंसि सतीश्ये देवासूक्तवादः पृथिव्याधर्मायुषेर्मधुमनिष्ये मधुदनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमती देवेभ्यो वाचमुद्यासगुंशुश्रोषेण्याम् मधुष्येभ्यस्तम् मा देवा अवन्तु शोभायै पितरो नुमदन्तु ॐ शान्ति शान्ति शान्तिः ॐ अग्निहोत्रात्मने हृदयाय नमः ॐ दर्शपूर्णमासात्मने शिरसे स्वाहा ॐ चातुर्मास्यात्मने शिखायै वजुट ॐ निरूढपशुपथात्मने कवदायहम् ॐ ज्योतिष्ठोमात्मने नेत्रत्रयाय भौषण ॐ सर्वकर्तात्मने अस्त्राय भट भूर्भुवस्सु करोमि दिग्विमोकः शुद्धस्फटिकसङ्काशं शुद्धविद्याप्रदायकम् शुद्धं पूर्णं चिदानन्दं सदाशिवमहं भजे ॐ जातवेदसे सुनवामसो ममराली यतो निदहाति वेदः सरः परिषदति दुर्गाणि विश्वा नामेव सिन्धुन्दुरितात्यग्निः तामग्निवर्णान् तपसा ज्वलन्तीं वैरोधनीं कर्मफलेषु दुष्टाम् दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानभ्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा गोश्च पृथ्वी बहुला न उर्ये भवातोकायतनया यशयोः विश्वानि नो दुर्गा जातवेदः सिन्धुन्नना वा दुरितातिपर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यविता तनूनाम् ऋतानाजितगुं सहमानमुग्रमग्निगुं भुवेम परमात्सधस्थात् सरः परिषदति दुर्गाणि विश्वा क्षामद्देवो अतिदुरिताद्यग्निः प्रद्दोषिकमेभ्यो अद्धरेषु धनाच्च होतारव्यश्च तत्सि स्वाञ्चान्ये तनवं विप्रयस्वा स्वभ्यं च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिद्धन्तवेन्द्रविष्टो न सञ्चरेम नागस्य पृष्ठमभिसंवदानो वैष्णवे लोकयहमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् ॐ संसमिद्युवसे वृषण्यग्ने विश्वान्यर्या इळस्पदे समिध्यसे स नो वसोऽन्याभरा सङ्गच्छध्वं संवदध्वं संवो मनांसि जानताम् ते
समानीव आत्मोदिः समाना हृदयानि वः समानवस्तु वो मनो यथा वस्तु सहासने ॐ नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नमः ओषधेभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ शान्तिः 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 आभिर्येभिर्यदतो नमो नमाप्याय हरिवो वर्धमानः यदा स्तोत्रभ्यो मयि गोत्रारुदासि भूयिष्ठभागो अधते स्याम ब्रह्म प्रावादिष्वतन्नो माहासीत् ॐ शान्तिः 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 विद्यादिकुटिलाप्रान्तभद्रसिंहासनस्थितम् तत्फटिकसङ्काशं गात्रं षल्लक्षणान्वितम् पद्मासनस्थं पञ्चास्यं पतिवक्त्रं त्रिलोचनम् विक्रियेच्छा विशालाक्षं ज्ञानचन्द्रकलान्वितम् भवलेशानवदनं वेदतत्पुरुषाननम् कृष्णाभोरमुखो वेदं रक्ताभोत्तरवक्त्रकम् सुश्वेतवश्चिवास्तीकं सद्यो जातं समूर्तिनम् नागोपवेदिनं शान्तं जटाखण्डेन्दुमण्डितम् शक्यशीशूलखड्वाङ्गवरं यज्ञकलाम्बुजम् दक्षिणे चाथवामे तु नमरुं बीजपूरकम् नागाक्षसूत्रनीलाब्जं बिभ्रालं पञ्चभिर्करैः हारगङ्गलकेयूरैः मुद्रिकाभिरलङ्कृतम् सञ्चित्यमूर्तेरुपरि शक्तिमातृविजृम्भरम् लिङ्गाकारो भवर्तेन भावने लिङ्गताद्यजेत् नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय नमः शिवाय
Shankara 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 Chandrasekhara Gangadhara Sumanohara Shankara Chandrasekhara Gangadhara Sumanohara Pahi Mam Abhayankara Mrityunjaya Parameshwara Chandrasekhara Gangadhara Sumanohara Shankara Chandrasekhara Gangadhara Sumanohara Pahi Mam Abhayankara Mrityunjaya Parameshwara Sundara Neelakantha Bharanetra Bhasmabhushita Sundara Neelakantha Bharanetra Bhasmabhushita Sundara Neelakantha Mrityunjaya Parameshwara Pahi Mam Abhayankara Mrityunjaya Parameshwara Shankara Chandrasekhara Gangadhara Sumanohara Shankara Chandrasekhara Gangadhara Chandrasekhara Gangadhara Sumanohara Shankara Chandrasekhara Gangadhara Sumanohara Pahi Mam Abhayankara
जय परमेश्वरा